अश्वूर्वामृतमध्यामस्तिनाद प्रमोदनीं श्रीमो देवी मोहये श्रीमादेवी जुषतां भगवती दुर्गा देवी महापादयोः पाद्यं जलं समर्पयामि चंद्रां प्रभाषां विश्वसाधरन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीवीं शरणं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वामिणे हस्तयोरर्घ्यं जलं समर्पयामि मुखे आचमन आदित्य वर्णे तपसोद जातो वनस्पतिस्थो ऋषोद विद्वः तस्य फलानि तपसानन्तो य अन्तरायाश्च बाह्या लक्ष्मीः मुखे आचमनीयं समर्पयामि मधुपर्कम् मधुपर्कम् ेनाहं मदुनो मदमेन परमेण रूपेणान्नाद्येन परमो नादोषादि ददीति मधुसमायुक्तं पादयुग्मं समन्वितं मधुकरकं गृहाणत्वं शुभदा भव शोभने भगवती राजराजेश्वरी नमः मधुपर्काचमर्यं समर्पयामि च सर्वाङ्गे स्नानयं जलम् तस्मात् जिजिया सर्वभूतारे चाह सामानि जिजीरे छन्दाग्नुंसि जिजीरे तस्माद्यजायत भूर्भुवः स्वः भगवती राजराजेश्वरी नमः सर्वाङ्गे स्नानियं जलं समर्पयामि स्नानियं पयः बोलो ॐ पावः
సమాయుక్తం స్నానార్థం ప్రతిగృహ్యతాం భగవతీ రాజరాజేశ్వరీ నమః. స్నానియం పంచామృతం సమర్పయామి, పంచామృతాం తే శుద్ధోదకం సమర్పయామి. గంధోదకం మాం మా త్వాం గంధర్వాఖన స్వామిందరస్వాం బృహస్పతిః త్వామోకదే సోమో రాజా విద్వాన్షమాదముచియత. భర్గవాసా భగవతి దుర్గా దేవీ నమః. గంధర్వారాం దురాధర్శామి పుష్టాంతరీణిమీ స్వరీం సర్వభూతానాం తామిహోపహవయే శ్రియం భగవతి రాజరాజేశ్వరీ నమః. స్నానియం గంధోదకం సర్వ్యామి గంధోదకాంత్య శుద్ధోదకం శుద్ధోదకాంత్య ఉద్వర్ధనం చ. భగవతి దుర్గాదేవీ నమః. దేహి సౌభాగ్యమారోగ్యం, దేహి మే పరమం సుఖం, రూపం దేహి జయం దేహి, యశో దేహి విశోజహి. విద్యావంతం విశశివంతం లక్ష్మీవంతం జనం కరో, రూపం దేహి జయం దేహి, యశో దేహి విశోజహి. యుగాది రాజరాజేశ్వరి నమః. మధువర్ధనస్నానం సమర్పయామి శుద్ధోదకం చ. తదో మహాభిషేకం శీతాక్షరుణస్థేరుగాయ పశుపతయే కర్ణాజామావలితారుద్రానభో రూపాః పార్జన్యాః శుద్ధోదకం సమర్పయామి. జగత్ విరాజమాన హోతీ మా భగవతి రాజరాజేశ్వరి, మా దుర్గే మయ్య, ఉన్కా మహాభిషేక్ హోనే జా రహా హై. సభీ భక్తో సే కరవత్ నివేదన హై ये सो गुल्ला बिल्कुल बंद करें, ये बच्चे बिल्कुल चुप हो जाना और एकाग्रचित होकर के माँ भगवती राजराजेश्वरी से प्रार्थना करेंगे. और देखो पूजा में से जो प्रधान है वो भाव है, तो भाव से आप जहाँ भी बैठे हैं करवत निवेदन करके भगवती का जो छाया चित्र है उसका निहारते हुए माँ भगवती से प्रार्थना करेंगे कि आप मेरी सकल पाप जो है इनका शमन करें और अपनी दया दृष्टि सदैव मुझ पे, मेरे परिवार पे, मेरे कुटुंब पे बनाए रखें. ऐसी प्रार्थना मां भगवती से आप सब करेंगे. जय जय भीषण कन्याभीकर बालकेट विरस हस्ता विरासेविता హస్తైశ్చక్రికటాసకేట విశిఖాశ్చాపం గుణం తర్జనీ విభ్రాణామనిలాత్మికాం శశిధరాం దుర్గాం త్రినేత్రాం భజే దుర్గే మయ్యా కీ జయ. ధీశ్వర విష్టరాం ఫణి ఫణోత్ తైశోర రత్నావళే భాస్వత్ దేహలతాం దివాకర నివాం నేత్ర త్రయోద్భాసితాం మల కుంభ కపాల నీరజతరాం చంద్రార్ధ చూర్ణం పరాం సర్వ భువనేశ్వరి మయ్యా కీ జయ.
कराभ्राहां कटाक्षैररितुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं त्रिपाणं त्रिशिखमपि करै हृद्वहन्तीं त्रिनेत्रां जी तो जरूर पूरो लाओ शुरू हो जाओ श्री स्वयं सुकृतिनां भवने स्वलक्ष्मी पापात्मनां कृति धियां हृदयेषु बुद्धि श्रद्धा सतां कुलजनां प्रभवस्य लज्जा तां त्वां नतः स्म परिपालय देवि विश्वं देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर् जगतो किलस्य प्रसीद विश्वे सरिता हि विश्वं त्वमीश्वरी देवि चराचरस्य शिवोवाच देवित्वं भक्तसुलभे सर्वकार्य विधायिनि कलहविकार सिद्धार्थोपायं ब्रूहि यत्नतः देव्योवाच श्रुणुरेव प्रवक्ष्यामि कलौ सर्वेष्ट साधनं मया तव स्नेहेनाप्यां वास्तुतिः प्रकाश्यते स्तोत्रमन्त्रस्य नारायणसर्वसूक्ष्मता श्री महाकाली महालक्ष्मी महासरस्वती प्रीत्य देवताः श्री दुर्गा प्रीत्यर्थं सप्तश्लोके स्नाने च विनियोगः ध्यानिनामपि चेतांसि देवी भगवती हि सा बलादृश्यमोहाय महामाया प्रयच्छति दुर्गे स्मृता हरशिभीतिमशेषजन्तु स्वस्थै स्मृता मतिमतीव शुभां ददासि सर्वोपकारकरणाय सदार्थचित्ता सर्वमङ्गल मङ्गले शिले सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते शरणागत दीनाथ परित्राण कराये सर्वस्यार्थि हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेहे सर्वसत्य समन्विते भयभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते रोगानशेषा नपुंसि तुष्टा हृष्टा कामान् सकलान्नभीष्टान् त्वामाश्रितानां न विपन्नराणाम् ैलयोग्यस्याखिलेश्वरी एवमेव त्वया कार्यामस्मद्वैरिविनाशनम् ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुष्वकमलानरे यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत्सति वंसते साधने भवप्रीता भवानी भवमोचिनी आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टा मातपा मनोबुद्धिरहङ्कार चित्तरूपा चिताचिति सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ता भाविनी भाव्या भव्या भव्या सदा गतिः शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा
सर्वेभ्यः दक्षकन्या दक्षयज्ञ विनाशिनी अपर्णा देववर्णा च पाटला पाटलावती पट्टाम्बर परिधाना कलमञ्जीर रंजिनी अमेय विक्रमा क्रूरा सुंदरी सुर सुंदरी वन दुर्गा च मातंगी मतंग मणिपूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुंडा चैव महारानी लक्ष्मीश्च पुरुषाकृति विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंग शुंग हनरी महिषा सुर मर्दिनी मधुकैटभ हंत्री च चंडमुंड विनाशिनी सर्वासुर विनाशा च सर्वदानव भागिनी सर्वशास्त्रमयी सत्या सर्वास्त्र धारिणी तथा अनेक शस्त्र हस्ता च अनेक दृश्य धारिणी कुमारी चैक कन्या च कैशोरी यवतीयते अप्रौढा चैव प्रौढा च मृत्युमात बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती करालिनी च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी येदं प्रवढे नित्यं दुर्गानां सतास्तिकम् न साध्यं विद्यते देवी त्रिशुलोकेश पार्वती धनं धान्यं सुतं जायां हयमनस्ति न मेन च चतुर्वर्गं तथा चान्देन मुक्तिं च शाश्वतीं कुमारी पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् पर्या भक्त्या पठे नाम सताष्टकम् तस्य सिद्धिर्भवेत्तेरि सर्वैः सर्वैरपि राजानो दाशितां यान्ति राज्यश्रेमवाप्नुया विलिख्य प्रपटे स्तोत्रम् सभवे संपदम् विश्वेश्वरीं जगद्धात्रीं स्थिति संहारकारिणी निद्रां भगवतीं विष्णोरतुलां तेजस प्रभो ब्रह्मोवाच तुम सारा तुम सदा तुम ही वसति कारा स्वर्णात्मिका सदा तुम अक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अव्यमात्रा स्थिता नित्या ज्ञानोचार्य विशेषता तमेव संध्या सावित्री तुम देवी जननी परा त्वेतद्धार्यते विश्वम् त्वेतत्सृज्यते जगत् त्वेतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपादम् स्थितिरूपा च कालने तथा संहरति रूपान्ते जगतो सजगन्मये महाविद्या महामाया महामायधा महास्मृति महामोहाच भवती महादेवी महाशरी प्रकृतिस्तं च सर्वस्य गुणते विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा
तम श्रेष्ठमीश्वरी तम भीष तम बुद्धिर्बोधलक्षण लज्जा पुष्टिस्तदा तुष्टिः तम शांति शांतिरेव च खड्गनी शूलनी घोरा गदनी चक्रणी तथा शंखिनी चापनी बाण भुषुण्डे परिगायुः सौम्या सौम्यतराशेष सौम्ये विस्तृति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सद् सद् वाकिलात्मिके तस्य सर्वस्य या शक्ति सा तं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगदिपात्यदियो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतमिहेश्वर विष्णुः शरीरग्रहण महमीशान एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सात्मित्थं प्रभावयिष्यै हृदारे देवि संस्तुता मोहये तौ दुराधर्ष वसुरो मदकैटभो प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तमेतौ महासुरो सर्वे देवा देवी मुपतस्तु काशीतं महादेवी सा प्रवीत अहं ब्रह्म स्वरूपिणी मत्तः प्रकृति पुरुषात्मकं जगत् शून्यं च शून्यच्च अहमानन्दानानन्दौ अहं विज्ञानाभिज्ञाने अहं ब्रह्मा ब्रह्मणि वेति दग्गे अहं पञ्चभूतानि पञ्चभूतानि अहमखिलं जगत् वेदोऽहम् अवेदोऽहम् विद्याहम् अविद्याहम् अजाहम् नजाहम् अधश्चोदञ्चतिर्यक्षाहम् अहम् रुद्रेभिर्वसुभिश्चरामि अहमादित्यैर्विश्वदेवैः अहम् वितरा वरुणो भुवो विभर्मि अहमिन्द्राग्नि अहमश्विना बभू अहम् सोमम् पश्चारम् पूषणम् भगम् ददामि अहम् विष्णो मरुक्रमम् ब्रह्माणवत् प्रजापतिम् ददामि अहम् ददामि यद्रविणम् हविष्मत्ते सुपराते यजमानाय सुन्वते अहम् राष्ट्रिये सङ्गमने वशूनाम् चिकितुषे प्रथमाय जीयानाम् अहम् सुवेति परमस्य मूढम् ममाय निरक्ष्वन्तः समुद्रे य एवम् वेद स देवीम् सम्बलमाप्नोति नब्दे देवा अब्रुवन् नमो देव्ये महादेव्ये शिवायै च तदन्नमा नमापकीर्ति भद्रायै नियताः प्रणतः स्मताम् तामग्निवरणाम् तपसा चलन्ति मयोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीम् शरणम् प्रपद्य महेश्वरान्नासीत्यै ते नमः देवी वाचमजनयन्त देवास्ताम् विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेषु मूर्षम् दुहानाधेनुर्वागसमानुपसुष्ठुतैः कालरात्रिम् ब्रह्मस्थिताम् वैष्णवीम् स्कन्दमातरम् सरस्वतीम् मजतिम् तक्षोद्धितरम् नमामः पावनाम् शिवाम् महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अतितर्यादनिष्ठा रक्षया दुहितादव ताम् देवान्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमलापचडपाणिर्गुहा हसा मातर्शुवा भ्रविन्द्रः पुनर्भुवा सकला मायाश्च पुरश्चेषा विश्वमाता दिव्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कसुधनुर्वाणधरा एषा श्रीमहाविद्या य एवम् वेद स शोकम् तरति नमस्ते अस्तु भगवति नमस्ते अस्तु भगवते मातरश्मान्ताय सर्वतः शेषाष्टौ वशवः शैशेकादशा रुद्राः शेषा द्वादशादित्याः शेषा विश्वे देवाः सोमपा असोमपाश्च शेषा यातधाना असुरा रक्षांसि सा च यक्षाः सिद्धाः
शेषा सत्वरस्तमांसी शेषा ब्रह्म विष्णुपदरूपिणी शेषा प्रजापतेन्द्र मनवः शेषा ग्रह नक्षत्र ज्योतींसी कला काष्ठाद काल रूपिणी तामहं प्रणोमि नित्यं पापापहारिणीं देवीं मुक्ति मुक्तिं प्रदायिनीं अनन्तां व्ययां श्रद्धां शरण्यां शिवदां शिवां व्यधिकार संयुक्तं वीतिहोत्र समन्वितं अर्धेन्दुलसितं देव्या बीजं सर्वार्थ साधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसा ध्यायन्ति परमानन्दामया ज्ञानाङ्गुराशयः वाङ्मया ब्रह्म सूस्तस्मात् षष्ट्रं वक्षसमन्वितः सूर्योवां श्रोतृबिन्दु संयुक्ताश्रुतीयकः नारायणेन सन्दर्शो वायुश्चाधरयुक्तकः विच्छेद वाण कोणा स्यात् महदानन्ददायक हृत्पुनरेक मध्यस्थां प्रातः सूर्यसमप्रभां पाशां कुशलां सौम्यां वरदावय हस्तकां त्रिनेत्रां रक्तवसनां भक्तकां दुहां भजे नमामि त्वां महादेवी महाभैरविनाशिनी महादुर्गप्रसन्नी महाकारुण्यरूपिणी यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते जीया यस्यान्तोर्लभ्यते तस्मादुच्यते अनन्ता यस्यालक्ष्मणोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्य जननमनोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणि तस्मादुच्यते नैका अत एवोच्यते अज्ञेया नन्दालक्षा नैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचार्य विघातिनी नमामि भो हेतोऽहं संसाराणवतारिणे इदमथर्वशीर्षंयोधीति स पञ्चाथर्वशीर्षफलमाप्नोति इदमथर्वशीर्षं ज्ञात्वा योचां स्थापयति शतलक्षं जप्त्वापि शोचा सिद्धिं न विन्दते शतमष्टोत्तरं चास्य परश्चर्यावधि स्मृतः दशवारं पणेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्याः प्रसादतः सायमधीयानो दिवस्कृतं पापमनाशयति प्रातरदेयानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रियञ्जानो अपापो भवति निषेधे त्रयसन्ध्यायां कृत्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवतासान्निध्यं भवति प्राणप्रतिष्ठायां दत्त्वा प्राणानां प्रतिष्ठां भवति भौमश्विन्या महादेवी संयुधो दत्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद उपनिषत् ऋषिरुवाच शक्रादय सुरगणारिहते त्रिवीर्ये तस्मिन्निरात्मनि सुरारिवेश देव्या जगदात्मशक्त्या निःशेष देव गण शक्ति समूह मूर्त्या तामम्बिकामखिल देव महर्षि पूज्याम् भक्त्या नतास्म विदधातु सुभानि साना यस्या प्रभाव मतुलम् भगवान् नन्तो ब्रह्माहरश्च नहि भक्तवरं बलञ्च सशम्बिकाखिल जगत् परिपालिनाय नासाय च शुभभयाशमतिं करोतु या श्री स्वयं सुकृतिनां भवनेश लक्ष्मी पापात्मनां कृति धियां हृदयेषु बुद्धि श्रद्धा शतांकुरजन प्रभवस्य लज्जा तां तां मतास्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्य
निरमसुरक्षयकारि भूरि किञ्च भवे सुचरिता नितः भूतानि सर्वेष्वदेव सुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न कियायसे हरिहरादिव्यप्यपार सर्वाश्रयाखिलमिदं जगदंश भूता मव्यापिता हि परमा प्रकृतिस्त्वमाद्य यस्याः समस्तशुरताः समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवे पितृगणस्य च प्रीतिहेतु रोच्चार्यसे तमदेव जनैश्वधातु या मोक्तिहेतुरविचिन्त्य महाभृतत् मभियास्यशेषु नियते प्रियतत्त्वशारे मोक्षार्थिभिर्मुनिभिरस्तसमास्ते दोषे विद्यासि स भगवती परमानि देवी शभृदात्मिका शुभविरगगशां निधान मदगीथरण्यपदिपाठवतां च शाम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमात्रिहन्ते मेधाशि देवि विधिता किल शास्त्रसारा दुर्गासि दुर्गभवसादरनूरसङ्गा श्रीकैटभारहृदये कृताधिवास गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अद्यद्भुतं प्रहतमा तरुषा तथापि वक्त्रं विलोक्य सहसा महिषा सुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकराल मुदयच्छ सांक सदृशाच्छ वयन्न सद्या प्राणान् ममोच महिषास् तदतीव चेत्रम् कैर्जीप्यते हि कुपितां तपदर्शनेन देवी प्रसीद परमा भवती भवाय सत्या विनाशयशिको प्रवती कुलानि विज्ञातमेतदधुने वयदस्तमेतं नेतं गलं सुविपुलं महिषासुरस्य संता जनपदे शुधनानि तेषां यसांसि न च सीदति धर्मवर्गा धन्यास्तरेव निभृतात् मजभीत्यगार येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकिला निसदैव कर्म ण्यत्याद्रितः प्रतिदिनं सुकृती करोति सर्गं प्रयाति च ततो भवती प्रसादा लोकत्रयेऽपि फलवाननुदेवि तेन दुर्गे स्मृता हर्षिभिः हिमशेषजन्तौ स्वस्थै स्मृता मतिमतीव शुभं ददासि दारिद्र्यदुःखभयात्।
त्रिणिकात्वदन्य सर्वोपकार करिणाय सदार्धचित्ता एभिर्हतैर्जगतु पैति सुखं तथैते कुर्वन्तु नाम नरिकाय चिराय पापम् संग्राम मृत्युमधिगम् व्यदिवं प्रयान्तो मत्वेति नो न महितान् विनिहंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषुया प्रणिणोषि सहस्रम् लोकान् प्रयान्तर्वप खडग प्रभानि करवेस्फुरणैस्तथो गृहे शूलाग्रकान्तिनिवहेन दृशो सुराणां यन्नागता विनयमन् शुमदन्दुखन्द योग्याननं तव विलोकयदान्तदेतत् दुर्वृत्तवृत्तशमनं तव देवशीलं रूपं तथेतदविचिन्त्यमतुर्यमन्ये वीर्यं च हन्ते हितवे प्रकटिते हृदयात्वेतम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपा समरणे स्थुरता च दृष्टा त्वय्येव देवि वरिदे त्रैलोक्यमेतदखिलम् रिपुना शरेण प्रातं त्वया समरमूर्धनिते हत्वा नीता दिवं रिपुगणा भयमाप्यपास्त मस्मात् मुन्मदसुरारिभवं नमस्ते तं वैष्णवेश तिरनन्तवीर्य विश्वास्य बीजं परिमासि माया सम्मोहितं ते विषमास्तमेतत् तं वै प्रसन्नाभुवि मुक्तिहेतुः तं वै प्रसन्ना भुवि मुक्तिहेतु तं वै प्रसन्ना भुवि मुक्ति हेतु ॐ अम्बे अम्बिके अम्बालिके दमानायते कश्चन सशस्तश्वगाः सुभद्रिकां सुनीमां श्रीश्चते लक्ष्मीशवर्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनुं यातं मा मुम्बई काणवगं मयि खाणा पावगानः सरस्वती वाजे विभाजिनीमते यजं वष्टुधिया वसुः अम्भुर्भुवः स्वः श्रीमहाकाली महालक्ष्मी महां सरस्वती स्वरूपिण्यै पराम्बायै जगदम्बायै दुर्गादेव्यै नमः महाभिषेकं समर्पयामि वसचेरारिगी अपने अपने माता पिताओं की नमक पार्वती बताए हर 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 महादेव देवसिद्वासवितुः प्रसवेश्विनुर्बाहुयां पूष्णो हस्ताभ्यां मा भगवती दुर्गा देव्यै नमः।
सर्वांगेशनारे राम समर्पयामि अंग प्रोक्षयाम ओम शुद्ध बाल सर्व शुद्ध बालो मणिवाल स्वश्विनासे दोसे ताक्ष अरुणस्ते रुद्राय पशुपतये कर्णाय महाभार रुद्रानभारूप पाजन्य जुम्मा शिव तमो रसस्य भार्गय देहनां शुदैरिव मातरः स्मारङ्गमामोच शिक्षयाय इन्वतन्वापो जनजताक्षदः ಅಂಗಾನಿ ಪ್ರೋಕ್ಷಯಾಮಿ ನಂಗಾಗಿ ಸಿಗುತ್ತೆ ಪ್ರೂಫ್ ಹೇಳಿದ್ರು.